अथ हिरण्यगर्भ सूक्तम्। ॐ हिरण्यगर्भस्तमवर्तताग्रे भूतस्य धातः पतिरेक आसीत्, सदा आधार पृथिवीन्द्यामुदेमां कस्मै देवाय हविषा विधेम। य आत्मदा बलदायस्य विश्व उपासते प्रशिषं यस्य देवाः, यस्य छायामृतं यस्य मृत्युः कस्मै देवाय हविषा विधेम। यः प्राणतो निमिषतो महित्वैक इद्राजा जगतो बभूव। य ईशे अस्य द्विपदश्चतुष्पदः कस्मै देवाय हविषा विधेम। यस्येमे हिमवन्तो महित्वा यस्य समुद्रं रसया सहाहुः। यस्येमाः प्रदिशो यस्य बाहू कस्मै देवाय हविषा विधेम। ये नद्योरुग्रा पृथिवी च दृढा येन स्वस्तभितं येन नाकाः। यो अन्तरिक्षे रजसो विमानः कस्मै देवाय हविषा विधेम। यं क्रन्दसी अवसातस्तभाने अभ्यैक्षे तां मनसारे जमाने। यत्राधिसूर उदितो विभाति कस्मै देवाय हविषा विधेम। आपो हयद्बृहतीर्विश्वमायन् गर्भं दधाना जनयन्तीरग्निम्। ततो देवानां समवर्तता सुरेकः कस्मै देवाय हविषा विधेम। यश्चिदापो महिना पर्यपश्यद्दक्षं दधाना जनयन्तीर्यज्ञम्। यो देवेष्वधिदेव एक आसीत् कस्मै देवाय हविषा विधेम। मानो हिंसीज्जनिताय पृथिव्यायो वादिवं सत्यधर्मा जजान। यश्चापश्चन्द्रा बृहतीर्जजान कस्मै देवाय हविषा विधेम। प्रजापतेन त्वधेतान्यन्यो विश्वा जातानि परिता बभूव। यत्कामास्ते जुहुमस्तन्नो अस्तु भयं स्यामपतयोरयीणाम्। ॐ